समर्पयति संभाषण संस्कृतं वार्तावाहिनी। लेखकः जनार्दन हेग्डे वर्यः। संस्कृत भारती प्रवाचकः राजेंद्र प्रसादः। नमस्ते। संतोषः प्राप्येत कथं? जीवनस्य लक्ष्यं किम् इति पृष्टे सति सर्वोऽपि वदति सुखेन संतोषेण संतृप्त्या च स्थातव्यम् इति मम उद्देशः इति। सर्वोऽपि जनः संतोष सुखादि प्राप्त्यर्थम् एव जीवति। प्रभूतं धनं भवेत् चेत् सुखम् इति भावयन्ति केचन। तदर्थमेव प्रयतन्ते ते। संचाराय कार्यानं, वासाय सर्वविध आनुकूल्योपेतं गृहम्, अनेकानि भोगसाधनानि च भवन्ति चेत् सुखं प्राप्येत इति चिन्तनं तेषाम्। अतः प्रभूतस्य धनस्य सम्पादनाय अहर्निशं प्रयतन्ते ते। केचन तु धनसम्पादनाय न्याय अन्यायादिकं न परिचिन्तयन्ति एव। एतत् सर्वं कृतवतः जनान् यदि वयं पृच्छेम किं भवता संतोषः सुखं वा प्राप्तम् इति, तर्हि उत्तरं भवति प्रायः न इत्येव। तदा प्रश्नः उद्भवेत्, एवं तर्हि सुखं संतोषः च कथं प्राप्येत? आनुकूल्यानि भोगसाधनानि यस्य जीवने न स्युः सः चिन्तयेत्, आनुकूल्य अभावकारणतः मम जीवने संतोषः नास्ति। येषां जीवने आनुकूल्यं स्यात् ते संतोषेण जीवन्ति इति। किन्तु आनुकूल्यवन्तः पृष्टाः चेत् ते अपि वदन्ति संतोषः मम जीवने नास्ति इत्येव। तस्मात् स्पष्टं यत् आनुकूल्यानि अवलम्ब्य न तिष्ठति सुखम् इति। लोके सुखम् अपेक्षमानाः जनाः धनं तद्वारा आनुकूल्यानि च सम्पादयितुं बहुधा प्रयतन्ते इत्येतत् सत्यं स्यात्। भ्रान्तिवशात् तथा आचरन्ति ते। आनुकूल्ये सति सुखं प्राप्येत एव ननु इति तेषां तर्कः। वस्तुतः सः न तर्कः अपि तु तर्काभासः। आनुकूल्यानि क्रेतुं शक्यानि न तु सुखसन्तोषादीनि। सुखसन्तोषादयः अन्तरङ्गनिष्ठाः धर्माः। बाह्यव्यापारेभ्यः प्राप्तुं न शक्याः ते। अन्तरङ्गपरिष्कारः भवेत् चेदेव सुखं प्राप्येत। सुखसन्तोषादयः कथं प्राप्तव्याः इति विषयः बहुषु भारतीयग्रन्थेषु विव्रियते। यदि आनुकूल्यप्राप्तितः एव सुखं प्राप्येत तर्हि ते ग्रन्थाः आनुकूल्यप्राप्तौ प्रयासः क्रियताम् इति उपादेक्ष्यन्। किन्तु कस्मिंश्चित् ग्रन्थे तथा उपदेशः न दृश्यते। तेषाम् उपदेशस्तु जीवनदृष्टिपरिवर्तनात् एव सुखं प्राप्तुं शक्येत इति। सन्तोषप्राप्तिविषये प्राचीनैः उक्तानि कानिचन वचनानि पश्यत। यदृच्छा लाभतो नित्यम् अलं पुंसो भवेदिति। या धीः तां ऋषयः प्राहुः संतोषं सुखलक्षणं। यदृच्छा लाभतो नित्यमलं पुंसो भवेदिति। या धीस्तां ऋषयः प्राहुः संतोषं सुखलक्षणं। याज्ञवल्क्य संहिता। ईश्वरेच्छया निजकर्मानुसारेण अन्नवस्त्रादीनि यानि प्राप्तानि स्युः तावता तृप्तिप्राप्तिः एव संतोषः इति अस्य श्लोकस्य आशयः। महर्षिः वदति संतोषः सन्निहितसाधनात् अधिकस्य अनुपादित्सा इति। वाचस्पतिमिश्रः कथयति प्राणयात्रा मात्रहेतोः अधिकस्य अनुपादित्सा संतोषः इति। तृष्णाभावः एव संतोषः इति तु सर्वेषामपि कथनस्य सारः। गीतायां
సంతోష సుఖలక్షణం ఇత్తం ఉక్తం. తామస సుఖం యదగ్రే చ అనుబంధే చ సుఖం మోహనమాత్మనః నిద్రా ఆలస్య ప్రమాదోత్థం తత్తామసం ఉదాహృతం. యదగ్రే చ అనుబంధే చ సుఖం మోహనమాత్మనః నిద్రాలస్య ప్రమోదోత్తం తత్తామసముదాహృతం. రాజస సుఖం విషయేంద్రియ సంయోగాత్ యత్తత్ అగ్రే అమృతోపమం పరిణామే విషమివ తసుఖం రాజసం స్మృతం. విషయేంద్రియ సంయోగాత్ యత్తత్ అగ్రే అమృతోపమం పరిణామే విషమివ తస్సుఖం రాజసం స్మృతం. సుఖం యత్ తత్ అగ్రే యత్ తదగ్రే విషమివ పరిణామే అమృతోపమం తస్సుఖం సాత్వికం ప్రోక్తం ఆత్మబుద్ధిప్రసాదజం. వయం తు లౌకికజీవనే నిరతాః ఉద్యోగ గార్హస్థ్యాదీని దైనందిన కార్యాణి సర్వాణి నిర్వర్తయంతః సుఖమపి ప్రాప్తుం ఇచ్ఛామః. అస్మదాదిభిః కిం కరణీయం ఏతదర్థం తదర్థం అత్ర ఉపస్థాప్యంతే కేచన బిందవః. మయా కం ఉద్దేశం మనసి నిధాయ జీవనీయం ఇతి ఆత్మా ప్రష్టవ్యః. సర్వేషామపి జీవనానాం కించన ఉద్దేశం భవతి ఏవ. తత్ యది స్పష్టం భవేత్ తర్హి జీవనస్వరూప నిశ్చయే ఆనుకూల్యం భవేత్. ఉద్దేశ్యం వినా అపి జీవనం యాపితం భవేత్ కింటు తస్య సాఫల్యం న్యూనం. అతః ఉద్దేశ్యం నిశ్చిత్య తదనుగుణతయా జీవనయాపనాత్ తృప్తిః ప్రాప్యేత. తస్మాత్ ఉద్దేశ నిశ్చయः స్యాత్ సర్వాదౌ. యత్ తృప్తిం దద్యాత్ తత్ కిం ఇతి నిశ్చిత్య తదనుగుణ జీవనం చేతవ్యం. సర్వవిధాని కార్యాణి తృప్తిం న యచ్చంతి. యత్ తృప్తిం దద్యాత్ తత్ కిం ఇతి అభిజ్ఞాతవ్యం. తతః తదనుగుణ జీవనయాపనాయ ప్రయాసः విధేయः. కదాచిత్ అనన్యగతికతయా ఇచ్ఛారహితేషు అపి కార్యేషు ప్రవర్తనీయం స్యాత్. అథవా వృత్యాది నిమిత్తం చితః మార్గः తృప్తిదాయకः న స్యాత్. కింటు తాదృశः మార్గः త్యక్తుం తు న శక్యः. తృప్తిదాయకం జీవనం న మమ ఇతి విషాదः న ప్రాప్తవ్యः. యతః తృప్తిః ప్రాప్యేత తస్య నిమిత్తం సమయదానస్య ఆరంభः కరణీయः. తదర్థం దత్తः సమయः తృప్తిదాయకः భవతి ఇత్యతః గచ్చతాకాలేన జీవనే తృప్తిः వర్ధేత. యది శక్యేత తర్హి తృప్తిదాయకాయ ఏవ కార్యాయ సమగ్రస్య సమయస్య దానం శ్రేయసే. తదభావే అపి తాదృశాయ కార్యాయ యథాశక్తి సమయం యచ్చద్భిః అస్మాభిः అవశ్యమేవ తృప్తిः ప్రాప్తుం శక్యా. కైశ్చిత్ తృప్తిः ఇష్యతే కింటు తృప్తిదాయకాయ జీవనాయ సమయదానే ప్రవృత్తిः న దర్శ్యతే. వివిధాన్ వ్యాజాన్ వదంతః తే కాలం యాపయంతి. తాదృశాः ప్రాయः జీవనే తృప్తిం ప్రాప్తుం న అర్హంతి. తృప్తిదాయకాయ కార్యాయ సమయదాన విషయే ఏ నైర్భర్యం దర్శయేయుః తే ఏవ తృప్తిం ప్రాప్తుం అర్హంతి. తత్ర అచలా శ్రద్ధా స్యాత్. ఇతః ఉద్దిష్టం ఫలం ప్రాప్యేత ఏవ ఇత్యత్ర పూర్ణః విశ్వాసः స్యాత్. శ్రద్ధావాన్ ఏవ ఫలం ప్రాప్నుయాత్. యత్ కార్యం చితం తత్ ఉచితం అభవత్ ఉత నా ఇతి సర్వదా చింతనం. ఇతః ఫలం ప్రాప్యేత కిం ఇతి సందేహः ఇత్యాదయः ప్రవృత్తయः పరిత్యక్తవ్యాः. దృఢే విశ్వాసే సతి ఫలం అవశ్యమేవ ప్రాప్యేత. ఫలం భవతి దైవాధీనం, ప్రయత్నः చ అస్మధీనः. అతः దైవాధీన ఫల విషయే
अधिकम् अवधानम् अदत्वा अस्मद् अधीने प्रयत्ने आधिक्येन अवधेयम्। प्रवृत्तेः आरम्भात् पूर्वं सम्यक् चिन्तनीयं। सुचिन्त्य आरब्धायां प्रवृत्तौ पुनः सन्देहः न कदापि प्राप्तव्यः। यत् कार्यं चीयते तदर्थं यावान् समयः देयः स्यात् तावान् समयः अवश्यमेव देयः। समयदानं विना किमपि कार्यं न शेष्यति। यावान् समयः देयः स्यात् तावान् समयः दीयेत चेदेव अभिलषितं फलं प्राप्येत। समयदानं नाम कार्यवृक्षस्य पोषणं। सम्यक् पोषितः एव वृक्षः उत्तमं फलं ददाति। यस्य पोषणे अपर्याप्तता स्यात् तस्य वृक्षस्य फलमपि अनुत्कृष्टम् एव भवेत्। केचन समयं बहुधा यच्छन्तः अपि फलस्य अप्राप्तिं मनसि निधाय फलप्राप्तेः किञ्चित् पूर्वं समयदानात् विरताः सन्तः फलप्राप्तितः वञ्चिताः भवन्ति। फलं तु कस्मिन् क्षणे लभ्येत इति न ज्ञायते। अतः फलप्राप्तिपर्यन्तम् अपि नैरन्तर्येण समयः देयः एव। सन्तोषप्राप्त्यादीनां तु समाप्तिकालः न भवति इत्यतः तृप्तिदायकाय कार्याय आजीवनं समयः देयः। समयदाने नैयत्यमपि भवति अति प्रमुखम्। अल्पं श्रमं कृत्वा केचन चिन्तयन्ति मया फलं न प्राप्तम् इति। कस्य निमित्तं कियान् श्रमः करणीयः इति कोऽपि न जानाति इत्यतः कृतः श्रमः पर्याप्तः उत अपर्याप्तः इति न ज्ञायते। अतः कर्तव्यबुद्ध्या श्रमः निरन्तरं करणीयः। श्रमदानविषये सन्धिमनोभावः अपि न स्यात्। यावान् समयः देयः स्यात् तावान् देयः एव। तत्र न्यूनता सम्पादनचिन्तनं न करणीयम्। अधिकापेक्षा न। यावत् प्राप्येत तावता संतृप्तिः सन्तुष्टिः च भवेत्। यः परिश्रमः क्रियेत ततः अधिकस्य फलस्य अपेक्षा न करणीया। यतः तावतः फलस्य अप्राप्तो निराशता अपि अधिका भवेत्। अपेक्षा न्यूना यदि भवेत् तर्हि निराशता प्राप्तिसंभावना अपि अल्पा। फलदानविषये भगवान् बहून् अंशान् पश्यति। फलप्राप्त्यर्हता मयि पर्याप्ततया अस्ति इति वयं चिन्तयेम, किन्तु भगवान् तत्र अपर्याप्ततां पश्येत्। तस्मात् एव फलम् अपेक्षिते काले अपेक्षितप्रमाणेन च न प्राप्येत। अतः एव उच्यते एतावत् एव प्राप्येत इति अपेक्षा एव मास्तु इति। यावत् प्राप्येत तावता सन्तोषप्राप्तिः एव समुचितः मार्गः। विघ्नान् मोहकतत्त्वानि वा प्राप्य परावृत्तिः न करणीया। कार्ये विघ्नाः बहुधा भवितुम् अर्हन्ति एव। अस्मल्लोपकारणतः अतर्किततया वा ते आपतन्ति। ते भवितुम् अर्हन्ति लघवः महा आकाराः वा अनेकविधाः अपि भवितुम् अर्हन्ति। केचन विघ्नाः प्रत्यक्षकार्यसम्बद्धाः, वृत्तिसम्बद्धाः, कुटुम्बसम्बद्धाः वा क्लेशाः अपि कार्ये बाधकाः भवन्ति वा। तावदेव न, अस्माकम् उत्साहस्य क्षीणता, मानसिकश्रान्तता इत्यादयः अपि विघ्नं कर्तुम् अर्हन्ति एव। एवं विघ्नाः भवन्ति अनेकविधाः। तेषु उपस्थितेषु अपि कार्यात् विरतिः न चिन्तनीया। उपायेन विघ्नान् निवार्य कार्ये अग्रे गमनं कथमिति चिन्तनीयं। दूर्वापादैः विमर्दिता अपि पश्वादिभिः खादिता अपि कालान्तरे पुनः पल्लविता भवति एव। अस्माकं व्यवहारः अपि तादृशः एव स्यात्। मोहकतत्त्वानि अपि अस्मान् कार्यात् चावयितुम् अर्हन्ति। यस्मिन् कार्ये प्रवृत्तं ततोपि उत्कृष्टं कार्यम् अस्मत्पुरतः
उपस्थितं भवेत् अस्मिन् कार्ये प्रवर्तनात् स्थानमानधनादिकं प्राप्येत इति चिन्तनम् अस्मासु उदयात् एतादृशैः कारणैः यः कार्यात् विरतिं प्राप्नुयात् सः जीवने सुखं तृप्तिं वा प्राप्तुं न अर्हेत्। समुद्रमथनकाले रत्नादीनि मोहकतत्त्वानि उपस्थितानि चेदपि निश्चितार्थात् देवानां विरतिः यथा न जाता तथा स्यात् अस्माकं व्यवहारः। नाहं कर्ता इति भावः सर्वदा मनसि स्थिरः भवतु। यथा यथा अग्रे गम्येत तथा तथा बहुषु लघुषु अंशेषु साफल्यं प्राप्येत। तदा मनसि भावः भवेत् एतत् सर्वं मया एव कृतम् इति। अयं भावः अहङ्कारं जनयति। अहङ्कारः उत्पन्नः इत्यस्य अर्थः अस्माकं पतनस्य आरम्भः जातः इति। पतनं तु कार्यविरतेः हेतुः। पतितस्य उत्थानमपि न हि सुकरम्। अतः पतनादिकं यथा न भवेत् तथा जागरूकता वोढव्या। भगवद्गीता अस्मान् स्मारयति निमित्तमात्रं भव इति। अहं निमित्तमात्रम् अस्मि इति भावः अस्मासु यावत् तिष्ठेत् तावत् वयं सुरक्षिताः स्याम। अहङ्कार विमूढात्मा एव अहं कर्ता इति मन्यते। विनीतात्मा तु कदापि तादृशं भावं न प्राप्नोति। वयं विनीतात्मनः स्याम। प्रेरणावर्धकानां सहवासः प्रेरणावारकानां दूरीकरणं च प्रयत्नेन चिन्तनीयम्। हेतुभूतः मार्गः चितः स्यात् तस्य निरन्तरानुसरणाय महती अंतःप्रेरणा आवश्यकी भवति। सा च अंतःप्रेरणा पुनः पुनः नवीकरणम् अपेक्षते। अतः प्रेरणावर्धकानां जनानां सहवासः प्रेरणावर्धकेषु तत्त्वेषु प्रवृत्तिः प्रेरणावर्धकानाम् अंशानां मननम् इत्यादिकं चिन्तनीयम्। तथैव प्रेरणावारकानां विषये तु विशेषजागरूकता आवश्यकी। यतः तेषां तथात्वं प्रेरणावारकत्वम् अस्माभिः न ज्ञायते एव बहुधा। यावत् वस्तुतत्त्वं ज्ञायेत तावता महती हानिः संजायेत। अतः तेषाम् अभिज्ञानविषये अधिकम् अवधानं देयम्। प्रेरणावर्धकतत्त्वस्य स्वीकरणं प्रेरणावारकस्य दूरीकरणं च अप्रयत्नसाध्यं न सर्वथा। विशेषप्रयत्नेन एव तदुभयम् अपि साधनीयम्। अधिकाधिकविनियोगः अधिकाधिकसन्तोषाय। बहवः चिन्तयन्ति यत् प्राप्तितः सन्तोषः जायते इति, किन्तु वस्तुस्थितिः भवति तद्विपरीता। प्राप्तितः प्राप्यमानः सन्तोषः क्षणिकः सन्तोषाभासः सः। दानात् विनियोगात् च प्राप्यमानः सन्तोषः अपारः अपूर्वः स्थिरः च। समयः श्रमः धनं प्रतिभा विद्या इत्यादयः ये अस्मासु स्युः ते सर्वे यथाशक्ति दातव्याः। दानाय अवसराः अन्वेष्टव्याः। असकृत् ते दातव्याः। तादृशानां दानम् अस्माकं स्वभावः स्यात्। तदा यः सन्तोषः प्राप्यते या तृप्तिः आसाद्यते तयोः परिमाणं वर्धते। निष्कल्मषता अपि सन्तोषस्य हेतुः। क्रोध मोह लोभादिभिः मनः यदा आक्रान्तं भवति तदा प्राप्तः अपि सन्तोषः अधिकतृप्तिं न ददाति। अतः ते मनसि यथा अधिककालं न तिष्ठेयुः तथा प्रयासः विधेयः। ते मनः यथा न प्रविशेयुः तथा तु कर्तुं न शक्यते। यतः तेषां बाह्यतत्त्वानां च सम्बन्धः भवति प्रगाढः। अन्यच्च सकृत् उत्पन्नाः क्रोधादयः कदाचित् केषुचित् तिष्ठन्ति दीर्घकालं यावत्। अल्पे एव काले ते मनस्तः यथा अपगच्छेयुः तथा कर्तुं तु प्रयत्नः अपेक्ष्यते। मनसः सज्जता अपेक्ष्यते।
एवं प्रयत्नं कृत्वा उत्पन्नानां क्रोधादीनाम् अल्पेन एव कालेन निवारणं चिन्तितं चेत् मनसः सन्तोषदशा सिद्ध्येत्। दीर्घकालं स्थिताः ते मनसः कालुष्यं जनयित्वा महतीं हानिं परिकल्पयन्ति। तस्मात् एव उच्यते मनसः निष्कल्मषता सम्पादनीया सर्वदा परिरक्षणीया च इति। अन्यः यदा लाभान्वितः भवेत् सन्तोषं च प्राप्नुयात् तदा वयमपि सन्तोषं प्राप्नुयाम। अन्यस्य सन्तोषं दृष्ट्वा सन्तोषप्राप्तिः वचनमात्रेण न अपि तु हृदयेन भवेत्। मनसः औदार्यम् अस्ति चेत् लाभान्वितः सन्तोषयुक्तः वा जनः अस्मदीयः इति भावना मनसि स्यात् चेदेव अस्माकमपि अन्तरङ्गं प्रफुल्लं भवेत्। अन्यस्मै सन्तोषं दातुं प्रयासः अपि अस्मान् सन्तोषयति। अतः यदा यदा अवसरः प्राप्येत तदा सर्वदा अन्यस्मै सन्तोषः देयः। सन्तोषं जनयेत् प्राज्ञः तदेव ईश्वरपूजनम् इति वदति सुभाषितम्। अवसरे प्राप्ते सन्तोषदानाय प्रयासः अवसरम् अन्विष्य सन्तोषस्य दानं च अस्माकं सन्तोषं वर्धयति। सन्तोषस्य जननाय अस्मच्छरीरे चतुर्विधाः रसदूताः हार्मोन्स् उत्पद्यन्ते इति वदति विज्ञानं। ते च एंडोर्फिन्, डोफमिन्, सेरोटिन्, ऑक्सिटोसिन् चेति। हासः, लघुविनोदः, शारीरकव्यायामः, जल्पनम् इत्यादयः कृताः चेत् एंडोर्फिन् नामकाः रसदूताः उत्पद्यन्ते। अन्ये अस्माकं प्रशंसां यदा कुर्युः साधुवादान् यदा वदेयुः तदा डोफमिन् नामकस्य रसदूतस्य उत्पत्तिः जायते। अन्येषां साहाय्यं यदा क्रियेत अन्येषां मनः यदा तोष्येत तदा धन्यताभावजन्यः सेरोटिन् नामकः रसदूतः उत्पद्यते। अन्येषां विषये या आत्मीयता दर्श्यते सांत्वनादिकं यत् क्रियते आलिंगन हस्तस्पर्श शिर आमर्शनादयः ये क्रियन्ते ते ऑक्सिटोसिन् नामकं रसदूतं जनयन्ति। एते चत्वारः अपि मानवजीवने अत्यावश्यकाः। एतेषु आदिमद्वयं प्राप्तिरूपं ततो अग्रिमद्वयं दानात् उत्पद्यमानम्। अतः अन्यसाहाय्यं साधुवादकथनम् अन्येषां प्रयासस्य अभिज्ञानम् आत्मीयता प्रदर्शनम् इत्यादयः कृताः चेत् अन्ये सन्तुष्यन्ति। वयमपि सन्तोषं प्राप्नुयाम। अतः एव प्राचीनैः उक्तं सन्तोषं जनयेत् प्राज्ञः तदेव ईश्वरपूजनम् इति। सन्तोषनात् सन्तोषः इत्येतत् तत्त्वम् अस्ति नितरां महत्त्वभूतं। सन्तोषनात् सन्तोषं प्राप्तुं प्रयासः एव उत्कृष्टः सर्वैः उपादेयः च। सन्तोषप्राप्तिमार्गः एषः एव। एते एव तत्सम्बद्धाः अंशाः इति नियमः तु नास्ति। प्रतिव्यक्ति सन्तोषप्राप्तिमार्गः विभिन्नः भवितुम् अर्हति। सर्वोऽपि एतदर्थं स्वीयम् एव मार्गम् अन्विष्य तम् अनुसर्तुम् अर्हति। स्वीयः मार्गः कः भवितुम् अर्हति इति तत्तज्जनेन स्वयं चिन्तनीयं। सन्तोषः बाह्यतत्त्वं न अवलम्बते अपि तु आन्तरङ्गिकं तत्त्वम् इति अंशः तु सर्वेषु अपि समानतया अन्वेति। धन्यवादः। नमस्ते। सम्भाषण संस्कृतं वार्तावाहिनी।